अथ 90 सर्गः। जाबालेस्तु वचः श्रुत्वा रामः सत्यपराक्रमः उवाच परया सूक्त्या बुद्ध्या विप्रतिपन्नया। भवान् मे प्रियकामार्थम् वचनम् यदिहोक्तवान् अकार्यम् कार्यसङ्काशमपथ्यम् पथ्यसन्निभम्। निर्मर्यादस्तु पुरुषः पापाचारसमन्वितः मानम् न लभते सत्सु भिन्नचारित्रदर्शनः। कुलीनमकुलीनम् वा वीरम् पुरुषमानिनम् चारित्रमेव व्याख्याति शुचिम् वा यदि वा शुचिम्। अनार्यस्त्वार्यसंस्थानः शौचाद्धीनस्तथा शुचिः लक्षण्यवदलक्षण्यो दुःशीलः शीलवानिव। अधर्मम् धर्मवेषेण यद्यहम् लोकसङ्करम् अभिपत्स्ये शुभम् हित्वा क्रियाम् विधिविवर्जिताम्। कश्चेतया नः पुरुषः कार्याकार्यविचक्षणः बहुमन्येत माम् लोके दुर्वृत्तम् लोकदूषणम्। कस्य यास्याम्यहम् वृत्तम् केन वा स्वर्गमाप्नुयाम्। अनया वर्तमानोऽहम् वृत्त्या हीनप्रतिज्ञया कामवृत्तोऽन्वयम् लोकः कृत्स्नः समुपवर्तते। यद्वृत्ताः सन्ति राजानस्तद्वृत्ताः सन्ति हि प्रजाः। सत्यमेवानृशंसं च राजवृत्तम् सनातनम्। तस्मात् सत्यात्मकम् राज्यम् सत्ये लोकः प्रतिष्ठितः। ऋषयश्चैव देवाश्च सत्यमेव हि मेनिरे। सत्यवादी हि लोकेऽस्मिन् परम् गच्छति चाक्षयम्। उद्विजन्ते यथा सर्पान्नरादनृतवादिनः। धर्मः सत्यपरो लोके मूलम् सर्वस्य चोच्यते। सत्यमेवेश्वरो लोके सत्ये धर्मः सदाश्रितः। सत्यमूलानि सर्वाणि सत्यान्नास्ति परम् पदम्। दत्तमिष्टम् हुतम् चैव तप्तानि च तपांसि च। वेदाः सत्यप्रतिष्ठानास्तस्मात् सत्यपरो भवेत्। एकः पालयते लोकमेकः पालयते कुलम्। मज्जत्येको हि निरय एकः स्वर्गे महीयते। सोऽहम् पितुर्निदेशम् तु किमर्थम् नानुपालये। सत्यप्रतिश्रवः सत्यम् सत्येन समयीकृतम्। नैव लोभान्न मोहाद्वा न चाज्ञानात्तमोऽन्वितः। सेतुम् सत्यस्य भेत्स्यामि गुरोः सत्यप्रतिश्रवः। असत्यसन्धस्य सतश्चलस्यास्थिरचेतसः। नैव देवा न पितरः प्रतीच्छन्तीति न श्रुतम्। प्रत्यगात्ममिमम् धर्मम् सत्यम् पश्याम्यहम् ध्रुवम्। भारः सत्पुरुषैश्चीर्णस्तदर्थमभिनन्द्यते। क्षात्रम् धर्ममहम् त्यक्ष्ये ह्यधर्मम् धर्मसंहितम्। क्षुद्रैर्नृशंसैर्लुब्धैश्च सेवितम् पापकर्मभिः। कायेन कुरुते पापम् मनसा सम्प्रधार्य तत्। अनृतम् जिह्वया चाह त्रिविधम् कर्म पातकम्। भूमिः कीर्तिर्यशो लक्ष्मीः पुरुषम् प्रार्थयन्ति हि। सत्यम् समनुवर्तन्ते सत्यमेव भजेत्ततः। श्रेष्ठम् ह्यनार्यमेव स्याद्यद्भवानवधार्य माम्। आहयुक्तिकरैर्वाक्यैरिदम् भद्रम् कुरुष्वः। कथम् ह्यहम् प्रतिज्ञाय वनवासमिमम् गुरोः। भरतस्य करिष्यामि वचो हित्वा गुरोर्वचः। स्थिरा मया प्रतिज्ञाता प्रतिज्ञा गुरुसन्निधौ। प्रहृष्टमानसा देवी कैकेयी चाभवत्तदा। वनवासम् वसन्नेव शुचिर्नियतभोजनः। मूलपुष्पफलैः पुण्यैः पितॄन् देवांश्च तर्पयन्। सन्तुष्टपञ्चवर्गोऽहम् लोकयात्राम् प्रवाहये। अकुहः श्रद्दधानः सन् कार्याकार्यविचक्षणः। कर्मभूमिमिमाम् प्राप्य कर्तव्यम् कर्म यच्छुभम्। अग्निर्वायुश्च सोमश्च कर्मणाम् फलभागिनः। शतम् क्रतूनामाहृत्य देवराट् गतः। तपांस्युग्राणि चास्थाय दिवम् प्राप्ता महर्षयः। अमृष्यमाणः पुनरुग्रतेजा निशम्य तन्नास्तिकवाक्यहेतुम्। अथाब्रवीत्तम् नृपतेस्तनूजो विगर्हमाणो वचनानि तस्य। सत्यम् च धर्मम् च पराक्रमम् च भूतानुकम्पाम् प्रियवादिताम् च द्विजातिदेवातिथिपूजनम् च पन्थानमाहुस्त्रिदिवस्य सन्तः। तेनैवमाज्ञाय यथावदर्थमेकोदयम् सम्प्रतिपद्य विप्राः। धर्मम् चरन्तः सकलम् यथावत्काङ्क्षन्ति लोकागममप्रमत्ताः। निन्दाम्यहम् कर्म कृतम् पितुस्तद्यस्त्वामगृह्णाद्विषमस्थबुद्धिम्। बुद्ध्या नयैवम् विधया चरन्तम् सुनास्तिकम् धर्मपथादपेतम्। यथा हि चोरः स तथा हि बुद्धस्तथा गतम् नास्तिकमत्र विद्धि। तस्माद्धियः शक्यतमः प्रजानाम् स नास्तिकेनाभिमुखो बुधः स्यात्। त्वत्तो जनाः पूर्वतरे द्विजाश्च शुभानि कर्माणि बहूनि चक्रुः। छित्त्वा सदेवम् च परम् च लोकम् तस्माद्विजाः स्वस्ति कृतम् हुतम् च। धर्मे रताः सत्पुरुषैः समेतास्तेजस्विनो दानगुणप्रधानाः। अहिंसका वीतमलाश्च लोके भवन्ति पूज्या मुनयः प्रधानाः। इति ब्रुवन्तम् वचनम् सरोषम् रामम् महात्मानमदीनसत्त्वम्। उवाच पथ्यम् पुनरास्तिकम् च सत्यम् वचः सानुनयम् च विप्रः। न नास्तिकानाम् वचनम् ब्रवीम्यहम् न नास्तिकोऽहम् न च नास्ति किञ्चन। समीक्ष्य कालम् पुनरास्तिको भवम् भवेय काले पुनरेव नास्तिकः। स चापि कालोऽयमुपागतः शनैर्यथा मया नास्तिकवागुदीरिता। निवर्तनार्थम् तव रामकारणात् प्रसादनार्थम् च मयैतदीरितम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 90 सर्गः।